श्रीमद्भागवतं 7வது स्कन्दं 10வது अध्यायम्। अथ 10मोऽध्यायः। नारद उवाच भक्तियोगस्य तत्सर्वमन्तरायतयार्भकः मन्यमानो हृषीकेशं स्मयमान उवाचः। प्रह्लाद उवाच मां प्रलोभयोद्भक्त्या आसक्तं कामेषु धैर्वरैः तत्सङ्गभीतो निर्विण्णो मुमुक्षुस्त्वामुपाश्रितः भृत्यलक्षणजिज्ञासुर्भक्तं कामेष्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यथा ते अखिल गुरो घटेत करुणात्मनः यस्त आशिष आशास्ते न स भृत्य स वैवणिक आशासानो न वैभृत्यः स्वामिन् याशेष आत्मनः न स्वामि भृत्यत स्वां यच्छमिच्छन् यो रातिशाशिषः अहं त्वकामस्त्वद्भक्तस्त्वं च स्वाम्यनपाश्रयः नान्यते हावयोरर्थो राजसेवकयोरिव यदि राशीष मे कामान् वरां स्वं वरदर्शभ कामानां हृद्य संरोहं भवतस्तु वृणे वरम् इन्द्रियाणि मनप्राण आत्मा धर्मो धृतिर्मतिः ह्रीश्रीस्तेजस्मृतिः सत्यं यस्य नश्यन्ति जन्मना विमुञ्चति यदा कामान् मानवो मनसि स्थितान् तर्ह्येव पुण्डरीकाक्ष भगवत्वाय कल्पते नमो भगवते तुभ्यं पुरुषाय महात्मने हरयेद्भुतसिंहाय ब्रह्मणे परमात्मने। नृसिंह उवाच नैकान्तिनो मे मयि जात्विकाशिष आशासते मुत्र च ये भवद्विदाः अथापि मन्वन्तरमेतदत्र दैत्येश्वराणामनुभुङ्क्ष्व भोगान् कथामदीयजुषमान प्रियास्त्वाम् आवेश्य मामात्मनि सन्तमेकम् सर्वेषु भूतेष्वधियं यमीशं यजस्व योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजवेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मामेष्यसि मुक्तबन्धः य एतत् कीर्तयेन्मह्यं त्वया गीतमिदं नरः त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते। प्रह्लाद उवाच वरं वरय एतत्ते वरदेशान्महेश्वर यदनिन्दत्पिता मे त्वाम् अविद्वांस्तेज ऐश्वरम् विद्धामर्षाशय साक्षात् सर्वलोकगुरुं प्रभुं भ्रातृहेति मृषा दृष्टि स्वद्भक्ते मयि साघवान् तस्मात् पिता मे पूयेत दुरन्तात् दुस्तरादघात् पूतस्ते भाङ्गसन्दृष्टस्तथा कृपणवत्सल। श्रीभगवान् उवाच त्रिसप्तभिः पिता पूतः पितृभिः सह तेन
यत्साधोऽस्य गृहे जातो भवान् वै कुलपावनः यत्र यत्र च मद्भक्ता प्रशान्ताः समदर्शिनः साधवः समुदाचारास्ते पूयन्त्यपि कीकटाः सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उच्चावशेषु दैत्येन्द्र मद्भावेन गतस्पृहाः भवन्ति पुरुषा लोके मद्भक्तास्त्वामनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपदृक् कुरु त्वं प्रेतकार्याणि पितुपूतस्य सर्वशः मदङ्गस्पर्शनेनाङ्ग लोकान् यास्यति सुप्रजाः पित्र्यं च स्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्तात कुरु कर्माणि मत्परः नारद उवाच प्रह्लादोऽपि तथा चक्रे पितुर्यत्साम्प्रदायिकं यथा आह भगवान् राजन्नभिषिक्तो द्विजोत्तमैः प्रसादसुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिः पवित्राभिः प्राह देवादिभिर्वृतः ब्रह्म उवाच देवदेवाखिलाध्यक्ष भूतभावनपूर्वज दिष्ट्या ते निहतपापो लोकसन्तापनोऽसुरः योऽसौ लब्धवरो मत्तो न वध्यो मम सृष्टिभिः तपोयोगबलोन्नद्धः समस्तनिगमानहन् दिष्ट्यास्य तनयसाधोर्महाभागवतोर्भकः त्वया विमोचितो मृत्योर्दिष्ट्या त्वां समितोऽधुना एतत् वपुस्ते भगवन् ध्यायत प्रयतात्मनः सर्वतो गोप्तृसन्त्रासान् मृत्योरपि जिघांसतः नृसिंह उवाच मैवं वरोऽसुराणां ते प्रेदय पद्मसम्भव वरक्रूरनिसर्गाणाम् अहिनाममृतं यथा नारद उवाच इत्युक्त्वा भगवान् राजंस्तत्रैवान्तर्दधे हरिः अदृश्य सर्वभूतानां पूजितपरमेष्ठिना ततः सम्पूज्य शिरसा ववन्दे परमेष्ठिनं भवं प्रजापतिं देवान् प्रह्लादो भगवत्कलाः ततः काव्यादिभिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादमकरोत्पत्तिम् प्रतिनन्द्य ततो देवा प्रयुज्य परमाशिषः स्वधामानि ययुराजन् ब्रह्माद्या प्रतिपूजिताः एवं तौ पार्षदौ विष्णो पुत्रत्वं प्रापितोऽधितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनश्च विप्रशापेन राक्षसोऽथौ बभूवतुः कुम्भकर्णदशग्रीवौ हतौ तौ रामविक्रमैः शयानो युधि निर्भिन्नः हृदयो रामसायकैः तच्चित्तो जहुतुर्देहं यथा प्राक्तनजन्मनि ताविहात पुनर्जातो शिशुपालकरोषर्जो हरो वैरानुबन्धेन पश्यतस्ते समीयतुः
येन पूर्वकृतं यत्तद्राजान कृष्णवैरिणः जुगुस्त्वन्ते तदात्मानः कीटपेशस्कृतो यथा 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 भगवतो भक्त्या परमयाभिधा नृपाशैध्यादयशात्म्यं हरेस्तचिन्तया ययुः आख्यातं सर्वमेतत्ते यन्मां त्वं परिपृष्टवान् दमघोषसुतादीनां हरेः सात्म्यमपि द्विषाम् येषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्यावदो यत्रादिदैत्ययोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिज्ञानं विरक्तिश्च याथात्म्यं चास्य वैहरेः सर्गस्थित्यप्ययेशस्य गुणकर्मानुवर्णनं परावरेषां स्थानानां कालेन व्यत्ययो महान् धर्मो भागवतानां च भगवान् येन गम्यते आख्यानेऽस्मिन् समाम्नातमाध्यात्मिकमशेषतः य एतत् पुण्यमाख्यानां विष्णुर्वीर्योपबृंहितं कीर्तये श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते ये दद्य आदिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयूथपवदं प्रयत्पठेत दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावमकुतो भयमेति लोकम् यूयं नृलोके बदभूरिभागा लोकं पुनाना मुनयोऽभियन्ति येषां गृहानवसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गम् सा वा अयं ब्रह्म महद्विमृग्य कैवल्यनिर्वाणसुखानुभूतिः प्रियसुहृद्व खलु मातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितम् मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष सात्वतां पतिः स एष भगवान् राजन् व्यथनोद्विगतं यशः पुरा रुद्रस्य देवस्य मयेनानन्दमायिना राजोवाच कस्मिन् कर्मणि देवस्य मयोऽहं जगदीशितुः यथा चोभचिता कीर्तिः कृष्णेनानेन कथ्यताम् नारद उवाच निर्जिता असुरा देवैर्युध्यनेनोपबृंहितैः मायेनां परमाचार्यं मयं शरणमाययुः स निर्माय पुरस्तिस्रो हैमिरौप्यायसिर्विभुः दुर्लक्ष्यापाय संयोगा दुर्विदर्क्य परिच्छदाः ताभिस्ते सुरसेनान्यो लोकांस्त्रीन् शेश्वरान् नृप स्मरन्तो नाशयाञ्चक्रो पूर्ववैरमलक्षिताः ततस्ते शेश्वरा लोका उपासाद्येश्वरं विभो त्राहि नस्तावकान् देव विनष्टां श्रीपुरालयैः अतानुगृह्य भगवान् मा वैष्टेति सुरान् विभुः शरं धनुषि सन्धाय पुरेश्वस्त्रं व्यमुञ्चत ततोऽग्निवर्णाय शव उत्पेतु सूर्यमण्डलात् यथा मयूखसन्दोहा
नादृश्यन्त पुरो यतः तैः स्पृष्टा व्यसव सर्वे निपेतु स्म पुरोकसः तानानीय महायोगी मयकूपरशे क्षिपत् सिद्धामृतरसस्पृष्टा वज्रसारो महोजसः उत्तस्तुर्मेघदलना वैद्युता इव वाग्नयः विलोक्य भग्नसङ्कल्पं विमनस्कं वृषध्वजं तदायं भगवान् विष्णोस्तत्रोपायमकल्पयत् वत्स आसीत् तदा ब्रह्मा स्वयं विष्णुरयं हि गौः प्रविश्य त्रिपुरं काले रसकूपामृतं पपौ ते सुराह्यभिपश्यन्तो न न्यषेधन्विमोहिताः तद्विज्ञाय महायोगी रसपालान्निदं जगौ स्वयं विशोकशोकार्तान् स्मरन्दैव गतिं च तां देवोऽसुरो नरोऽन्यो वा नेश्वरोऽस्ति कश्चन आत्मनोऽन्यस्य वदिष्टं दैवेनापोहितुं त्वयोः अतासौ शक्तिभिः स्वाभिः शाम्भो प्रधानिकं व्यधात् धर्मज्ञानविरक्त्यरुद्धि तपोविद्याक्रियादिभिः रतं श्रुतं ध्वजं वाहन् धनुर्वर्मशरादियत् सन्नद्धो रथमास्ताय शरं धनुरूपाददे शरं धनुषि सन्धाय मुहूर्तेऽभिजिदीश्वरः ददाह तेन दुर्भेद्या हरोथ त्रिपुरो नृप दिवि दुन्दुभयो नेतो विमानशतसङ्कुलाः देवर्षिपितृसिद्धेशा जयति कुसुमोत्करैः अवाकिरञ्जगुर्हृष्टा ननृतुश्चां सरोगणाः एवं दग्ध्वा पुरस्तिस्रो भगवान् पुरः नृप ब्रह्मादिभिस्तूयमानः स्वधाम प्रत्यबध्यत एवं विधान्यस्य हरे स्वमायया विडम्बमानस्य नृलोकमात्मनः वीर्याणि गीतान् ऋषिभिर्जगद्गुरोर्लोकान् पुराणान्यपरं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः। श्रीहरिये नमः। श्रीहरिये नमः। श्रीहरिये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।